गणपतये इदं नमः। ॐ सत्सभेशाय विद्महे कनकसभाय धीमहि तन्नो सभापति प्रचोदयात् स्वाहा। ॐ सत्सभेशाय विद्महे कनकसभाय धीमहि तन्नो सभापति प्रचोदयात् स्वाहा। ॐ सत्सभेशाय विद्महे कनकसभाय धीमहि तन्नो सभापति प्रचोदयात् स्वाहा। ॐ सत्सभेशाय विद्महे कनकसभाय धीमहि तन्नो सभापति प्रचोदयात् स्वाहा। ॐ सत्सभेशाय विद्महे कनकसभाय धीमहि तन्नो सभापति प्रचोदयात् स्वाहा। ॐ सत्सभेशाय विद्महे कनकसभाय धीमहि तन्नो सभापति प्रचोदयात् स्वाहा। महादेवाय नमः। श्री सभेशाय इदं नमः। ॐ ऊर्ध्वताण्डवाय विद्महे गजताण्डवाय धीमहि तन्नो ताण्डव प्रचोदयात् स्वाहा। ॐ ऊर्ध्वताण्डवाय विद्महे गजताण्डवाय धीमहि तन्नो ताण्डव प्रचोदयात् स्वाहा। ॐ ऊर्ध्वताण्डवाय विद्महे गजताण्डवाय धीमहि तन्नो ताण्डव प्रचोदयात् स्वाहा। ॐ ऊर्ध्वताण्डवाय विद्महे गजताण्डवाय धीमहि तन्नो ताण्डव प्रचोदयात् स्वाहा। ॐ ऊर्ध्वताण्डवाय विद्महे गजताण्डवाय धीमहि तन्नो ताण्डव प्रचोदयात् स्वाहा। ॐ ऊर्ध्वताण्डवाय विद्महे गजताण्डवाय धीमहि तन्नो ताण्डव प्रचोदयात् स्वाहा। ऊर्ध्वताण्डव स्वामिने इदं नमः। ॐ सित्सभेशाय विद्महे पुत्सभाय धीमहि तन्नो कनकसभापति प्रचोदयात् स्वाहा। ॐ सित्सभेशाय विद्महे पुत्सभाय धीमहि तन्नो कनकसभापति प्रचोदयात् स्वाहा। ॐ सित्सभेशाय विद्महे पुत्सभाय धीमहि तन्नो कनकसभापति प्रचोदयात् स्वाहा। ॐ सत्सभेशाय विद्महे पुत्सभाय धीमहि तन्नो कनकसभापति प्रचोदयात् स्वाहा। ॐ सत्सभेशाय विद्महे पुत्सभाय धीमहि तन्नो कनकसभापति प्रचोदयात् स्वाहा। ॐ सत्सभेशाय विद्महे पुत्सभाय धीमहि तन्नो कनकसभापति प्रचोदयात् स्वाहा। ॐ सत्सभेशाय विद्महे पुत्सभाय धीमहि तन्नो कनकसभापति प्रचोदयात् स्वाहा। श्री कनकसभापति इदं नमः। ॐ चित्रसभेशाय विद्महे रत्नसभाय धीमहि तन्नो सभापति प्रचोदयात् स्वाहा। ॐ चित्रसभेशाय विद्महे रत्नसभापति धीमहि तन्नो सभापति प्रचोदयात् स्वाहा। ॐ चित्रसभेशाय विद्महे रत्नसभापतिश्च धीमहि तन्नो सभापति प्रचोदयात् स्वाहा। ॐ चित्रसभेशाय विद्महे रत्नसभापतिश्च धीमहि तन्नो सभापति प्रचोदयात् स्वाहा। ॐ चित्सभेशाय विद्महे कनकसभाय धीमहि तन्नो सभापति प्रचोदयात् स्वाहा। ॐ ऊर्ध्वताण्डवाय विद्महे रत्नसभापतिश्च धीमहि तन्नो ऊर्ध्वताण्डव प्रचोदयात् स्वाहा। ॐ ऊर्ध्वताण्डवाय विद्महे रत्नसभापतिश्च धीमहि तन्नो ऊर्ध्वताण्डव प्रचोदयात् स्वाहा। ॐ ऊर्ध्वताण्डवाय विद्महे रत्नसभापतिश्च धीमहि तन्नो ऊर्ध्वताण्डव प्रचोदयात् स्वाहा। रत्नसभापतिभ्यश्च वो नमः। बहुटी सहस्राक्षर भरमे व्योमन्। ओम ओंकारदाण्डवाय स्वाहा। ओम सदाशिवदाण्डवाय स्वाहा। ओम महेश्वरदाण्डवाय स्वाहा। ओम रुद्रदाण्डवाय स्वाहा। ओम व्योमदाण्डवाय स्वाहा। ओम दलाग्रदाण्डवाय स्वाहा। ओम अनवरदाण्डवाय स्वाहा। दाण्डवाय स्वाहा। ओम वसिदाण्डवाय स्वाहा। ओम कुक्कुटदाण्डवाय स्वाहा। ओम भृङ्गिदाण्डवाय स्वाहा। ओम कालदाण्डवाय स्वाहा। ओम हंसावददाण्डवाय स्वाहा। ओम ज्ञानसुन्दरदाण्डवाय स्वाहा। ओम ब्रह्मानन्ददाण्डवाय स्वाहा। ओम अभयप्रददाण्डवाय स्वाहा। ओम आलास्यदाण्डवाय स्वाहा। ओम स्वरूपदाण्डवाय स्वाहा। ओम मूर्तिदाण्डवाय स्वाहा। ओम सदाशिवदाण्डवाय स्वाहा। ओम निरामयदाण्डवाय स्वाहा। ओम नित्यानन्ददाण्डवाय स्वाहा। ओम कैवल्यदाण्डवाय स्वाहा। ओम मोक्षदाण्डवाय स्वाहा। ओम भृङ्गिदाण्डवाय स्वाहा। ओम वाचामगोचरदाण्डवाय स्वाहा। ओम ज्ञानस्वरूपदाण्डवाय स्वाहा। ओम अघारदाण्डवाय स्वाहा। ओम जगन्मोहनदाण्डवाय स्वाहा। ओम हेलाग्लिदाण्डवाय स्वाहा। ओम सर्पदाण्डवाय स्वाहा। ओम अक्षरदाण्डवाय स्वाहा। ओम अश्वदाण्डवाय स्वाहा। ओम गजसंहारदाण्डवाय स्वाहा। ओम अष्टादशदाण्डवाय स्वाहा। ओम सभेशादाण्डवाय स्वाहा। ओम अप्रमेशदाण्डवाय स्वाहा। ओम तृणोदरदाण्डवाय स्वाहा। त्रैलोक्यसुन्दरदाण्डवाय स्वाहा। सुन्दरदाण्डवाय स्वाहा। ओम रूपिणीदाण्डवाय स्वाहा। ओम कालीदाण्डवाय स्वाहा। ओम स्वरूपदाण्डवाय स्वाहा। ओम मूर्तिदाण्डवाय स्वाहा। ओम सदाशिवदाण्डवाय स्वाहा। ओम निरामयदाण्डवाय स्वाहा। ओम नित्यानन्ददाण्डवाय स्वाहा। ओम कैवल्यदाण्डवाय स्वाहा। मोक्षदाण्डवाय स्वाहा। ओम वाचामगोचरदाण्डवाय स्वाहा। ओम अघोरदाण्डवाय स्वाहा। ओम विश्वरूपदाण्डवाय स्वाहा। ओंकारदाण्डवाय स्वाहा। विजयदाण्डवाय स्वाहा। भीमदाण्डवाय स्वाहा। महाप्रलयदाण्डवाय स्वाहा। भद्रदाण्डवाय स्वाहा। आदिप्रलयदाण्डवाय स्वाहा। भैरवदण्डदाण्डवाय स्वाहा। महाष्टदंसदाण्डवाय स्वाहा। महांघारदाण्डवाय स्वाहा। उग्रदाण्डवाय स्वाहा। महायज्ञदाण्डवाय स्वाहा। कालानन्ददाण्डवाय स्वाहा। महानन्ददाण्डवाय स्वाहा। छन्दप्रचण्डदाण्डवाय स्वाहा। महाप्रचण्डदाण्डवाय स्वाहा। रत्नसभापतिदाण्डवाय स्वाहा। कनकसभेशाय स्वाहा। ओम रत्नसभादाण्डवाय स्वाहा। रजतसभापतिदाण्डवाय स्वाहा। ताम्रसभापतिदाण्डवाय स्वाहा। चित्रसभापतिदाण्डवाय स्वाहा। कामदहनदाण्डवाय स्वाहा। महानन्ददाण्डवाय स्वाहा। नन्दिदाण्डवाय स्वाहा। शक्तिदाण्डवाय स्वाहा। ओम कालालदाण्डवाय स्वाहा। ओम अग्निरुद्रदाण्डवाय स्वाहा। पजञ्जलिदाण्डवाय स्वाहा। वृषोधनदाण्डवाय स्वाहा। वृषभदाण्डवाय स्वाहा। मुत्यदाण्डवाय स्वाहा। प्रयदाण्डवाय स्वाहा। विनोददाण्डवाय स्वाहा। निशाञ्चलदाण्डवाय स्वाहा। परिभ्रमणदाण्डवाय स्वाहा। उद्दण्डदाण्डवाय स्वाहा। सर्वदाण्डवाय स्वाहा। ऊचितदाण्डवाय स्वाहा। कराभृदन्तदाण्डवाय स्वाहा। पञ्जाकृत्यदाण्डवाय स्वाहा। गौरीदाण्डवाय स्वाहा। बिन्दुमध्यदाण्डवाय स्वाहा। कलारूपदाण्डवाय स्वाहा। वीरकोष्ठिप्रियारूपदाण्डवाय स्वाहा। मुनिदाण्डवाय स्वाहा। भुजङ्गमुनिदाण्डवाय स्वाहा। तत्त्वानन्ददाण्डवाय स्वाहा। कल्याणदाण्डवाय स्वाहा। कामकोटिदाण्डवाय स्वाहा। मनोज्ञदाण्डवाय स्वाहा। अक्षयादनदाण्डवाय स्वाहा। ब्रह्मदाण्डवाय स्वाहा। पञ्चाक्षरदाण्डवाय स्वाहा। शुद्धदहनदाण्डवाय स्वाहा। अजपानटनदाण्डवाय स्वाहा। विषानन्दनन्दाय स्वाहा। ओम पतञ्जलिदाण्डवाय स्वाहा। व्याघ्रपादताण्डवाय स्वाहा। श्री शिवकामसुन्दरी अम्बिका समेत सित्सभेशाय स्वाहा। सरस्वती। सौख्य प्रकृतिर्बलारम्भयच्छन्तु सौख्य सञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सोमनश्च मे भद्रञ्च मे श्रेयश्च मे वशश्च मे यशश्च मे भगश्च मे देवामित्रोतो योधावादित्यः परमपुरुषस्य ये रुद्रो देवता शिवाये बीजं शिवराये शक्तिः महादेवाये कीलकं श्रीरामराजप्रधानसिद्ध्यर्थे देवी योगः अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरोधबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः सर्वत्रत्वात्मने करतलकरवृत्ताभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वसते निरोधपशुबन्धात्मने कवचाय हं ज्योतिष्टोमात्मने नेत्रत्रयाय भूषणे सर्वक्रत्वात्मने हस्ताय वहे भूर्भुवस्सुवयामिलिबन्धः ज्ञानम् आपादानपस्फलाङ्गभुवनब्रह्माण्डमालिस्फुरणे ज्योतिष्पादिकलिङ्गमौलिविलसत्पूर्णे भवाङ्गामुखैः हस्तोदातमेनमेनमनिजं रुद्राजवाचार्यभग्न ध्याये दीक्षितशुद्धये त्रिभुवनं पित्रो विसञ्जये शिवम् ब्रह्मा कल्याणदेहाभिमहिमरुतापासमानाभुजङ्गैः वन्दे कालाकमर्तालितकलितला शान्तिः शान्तिः शान्तिः। ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्योदातवे नमः नमस्ते सुदन्तने पादभ्यामुदते नमः या वयसः शिवतमाशिवं बभूवते तनुः शिवाकरव्यायाकपदया नो रुद्रमया या मे रुद्रशिवा तनूरघोरापापकाशिनी त्वया नः सर्वानन्दमया गिरिसन्धाभिजापसीः यामिदं गिरिसन्धहस्ते परिषत्तमे शिवाङ्गिरित्रदाङ्गुरमागिरंसे पुरुषं जगते शिवेन वचसा गिरिसाक्षापदामसै यदा नः सर्वविद्जगते यक्ष्मदुपायति शङ्किने सेनानां पतये नमो नमो विशङ्किने श्रीमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते आयूनां पतये नमो नमो निषेधवे परिजनायारण्यानां पतये नमो नमः शिखादिभ्यादिनागं दभ्यामर्तनां पतये नमो नमो शनभ्यो नक्कन्दरभ्यः प्रकरुणानां पतये नमो नमो वज्रेजिने गिरिधराय कुलञ्जानां पतये नमो नमः ईशमभ्यो रङ्गाविभ्यश्च वो नमो नमः रङ्गानेभ्यः प्रतिजनानेभ्यश्च वो नमो नमः आयज्ञभ्यः वो नमो नमः विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वमभ्यो जाग्रभ्यश्च वो नमो नमः श्रेष्ठभ्यो रामभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमो उदराभ्यश्च ब्रह्मणेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो ग्राहेभ्यो ग्राहपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरोधेभ्यो स्वरूपेभ्यश्च वो नमो नमो महद्भ्यः तुल्यकेभ्यश्च वो य नमः सूर्याय च नरस्याय च नमो नाद्याय च वैभञ्जाय च नमः पूर्याय तावत्याय च नमो भस्याय रावस्याय च नमो मेघ्याय च विद्युत्याय च नम एन्द्रियाय च गभ्याय च नमो वाक्याय च वेन्द्रियाय च नमो वाक्तव्याय च वाक्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः सङ्गाय च पशुपतये च नमो रुद्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अग्रे सहनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्वराय च नमः शिवाय च शिवराय च नमः तीर्थ्याय च कूल्याय च नमः भार्याय च भार्याय च नमः प्रकरणाय च। षडोभेभ्यो नमो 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 महद्भ्यः क्षुल्लकेभ्यो नमो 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 रजेभ्यो रजेभ्यो नमो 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 रजेभ्यो नमो नमो नमः सेनाभ्यः सेनाभ्यो नमो नमो नमः क्षत्रुभ्यो शत्रुहीरेभ्यो नमो नमो नमः दक्षेभ्यो रजगारेभ्यो नमो नमो नमः पुरारेभ्यः कुमारेभ्यो नमो नमो नमः पुण्येभ्यो निशालेभ्यो नमो नमो नमः इन्द्रेभ्यो नमो नमो नमः मृगेभ्यो शनेभ्यो नमो नमो नमः शोभ्यो शबलेभ्यो नमो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च व्यक्तकेताय च नमः सहस्राक्षाय च चन्द्रने च नमो गिरिजाय च जगन्नाय च नमो वीरत्तमाय च जमरे च नमो स्वाय च वामनाय च नमो सहरे च परिजीवे च नमो वृद्धाय च समृद्धये च नमो क्रियाय च प्रथमाय च नमः जपैराजाय च नमः शीघ्रियाय च सेभ्याय च नमो और्म्याय च वस्म्याय च नमः श्रोत्याय च भीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः मध्यमाय च प्रगल्भाय च नमो जगन्याय पत्न्याय च नमः सोभ्याय च प्रतिचर्याय च नमो याम्याय च क्षेम्याय च नमः वरप्रद्याय च कल्याय च नमः श्लोक्याय च अवधान्याय च नमः वन्याय च दक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः सुजैनाय च सुरदाय च नमः शूराय च विन्दते च नमो वर्मिणे च परोहिणे च नमः बिल्बिणे च कवचने च नमः सुराय च सुरसेनाय च नमः दुर्गभ्याय च हरण्याय च नमः ऋषवे च प्रजाय च नमो सौराय च प्रगिताय च नमो निषङ्गिते च तुपये च नमस्तीक्ष्णे च मेधाय च नमः स्वायुधाय च तन्वने च नमः श्रुत्याय च पत्याय च नमः घाट्याय च दीप्याय च नमः ज्योत्याय च दस्याय च नमो नाद्याय च वैवृताय च नमः गोप्याय च वट्याय च नमः वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च महीध्याय च रत्याय च नमः वात्याय च रेष्म्याय च नमः वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो रेवदाय च दूरेवदाय च नमो अखिलेयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे नमः याभवे नमः नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः दीर्घ्याय च गौर्याय नमः भार्याय च भार्याय च नमः प्रकरणाय च उद्धरणाय च नमः दार्याय च राज्याय च नमः शक्त्याय च सैन्याय च नमः शिखराय च प्राज्ञाय च नमः हिरण्याय च प्रपद्याय च नमः किरिन्दलाय च क्षेणाय च नमः कपर्दने च बलदये च नमः औगोद्याय च गिरिज्ञाय च नमः कल्प्याय च नमस्ते भगवः याते सहस्रकं हेदयान्यवस्मन्निवपन्ताः। नीलग्रीवाश्रीकण्ठाः।